ओम सहस्रधैर्यशन्धैवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वदपरमां नित्यं विश्वं नारायणं हरे विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महादेहं विश्वात्मानं परागणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरब्रह्मा तत्त्वन्नारायणः परः नारायणपरोऽध्यात्मानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते विना अन्तर्बहिश्च तत्सर्वं नारायणस्थितः अनन्तमप्रियं कविकं समुद्वेदं विश्वशम्भुवं पद्मकोशाप्रतीकाशं हृदयाञ्चाप्यजोपक अधोलिष्टाविदस्यातेराभ्यामुपरितिष्ठति ज्वानबाधाकुलं भातिः विश्वस्यागतरं महत् सन्ततकं शिलाविस्तरं भक्त्याकोशसन्धिवं तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारग्ने विश्वासर्विश्वतोमुखः सोक्तवग्निवदन्तिष्ठन्नाहारवचरकविः ईदगोत्तमदशाहिरस्मायस्तस्य सन्ततः नन्दाविश्वं देहमादातरमस्तकः तस्य मध्ये वन्दिशिखा अणियोद्भागवस्थितः नीललोकतमद्वस्वादध्वल्लेके भवास्वः ईवारशोकमत्पन्नपीठभास्वत्वणोपः तस्यासिकाय मध्ये परमात्मा व्यवस्थितः अब्रह्म स शिवः सह निसिन्धसोऽक्षरः परमस्वराट् ॐ तद्ब्रह्म ॐ तद्राजो ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वं भवत्पुरो नमः अन्तःस्तरजगोदेषु महाजं विश्वमूर्तिषु त्वं यज्ञस्तं शर्कारस्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं आयुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मबोधस्वरो प्रजापतिः गोपां पुष्पं भेद पुष्पवान् प्रजावाः पशुमान् भवति चन्द्रमाः अपा पुष्पं पुष्पवान् प्रजावाः पशुमान् भवति एवं वेद गोपावायतनं भेद आयतनवान् भवति निर्वापावायतनम् आयतनवान् भवति योग्नेरायतनं वेद आयतनवान् भवति यापो वै आत्मेरायतनम् आयतनवान् भवति एवं वेद योपावायतनं वेद आयतनवान् भवति वायुर्वापावायतनम् आयतनवान् भवति योपायोरायतनं वेद आयतनवान् भवति यापो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपावायतनं वेद आयतनवान् भवति असोभैतबन्धपावायतनम् आयतनवान् भवति यो विश्वतपद आयतनं वेद आयतनवान् भवति यापो वै यामश्वतपद आयतनम् आयतनवान् भवति एवं वेद योपावायतनं वेद आयतनवान् भवति चन्द्रमापावायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति यापो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपावायतनं वेद आयतनवान् भवति नक्षत्राणि वापावायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति यापो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद
पर्जन्यस्यागतनं वेद आयतनपान्धवते आपो वै पर्जन्यस्यागतनम् आयतनपान्धवते एवं वेद जोपामागतनं वेद आयतनपान्धवते संवत्सरो भापामागतनम् आयतनपान्धवते यत्संवत्सरस्यागतनं वेद आयतनपान्धवते आपो वै संवत्सरस्यागतनम् आयतनपान्धवते एवं वेद योऽस्वनामं प्रतिष्ठितं वेद तत्रैव तिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवे च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् गणाधिनाथाय विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् दाशरथाय विद्महे जानकीवल्लभाय धीमहि तन्नः श्रीरामचन्द्रः प्रचोदयात् आञ्जनेयाय विद्महे महाबलाय धीमहि तन्नो हनुमान् प्रचोदयात् वज्रनकाय विद्महे तीक्ष्णतमस्ताय धीमहि तन्नो नारसिंहः प्रचोदयात् एकात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वैश्वानराय विद्महे नारीराय धीमहि तन्नो अग्निः प्रचोदयात् भास्कराय विद्महे महादिव्यकराय धीमहि तन्नो आदित्यः प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् आञ्चजन्याय विद्महे पापवानाय धीमहि तन्नः शङ्खः प्रचोदयात् सरस्वत्यै च विद्महे विद्यारूपिण्यै च धीमहि तन्नो वाग्देवीः प्रचोदयात् अन्नपूर्णायै विद्महे सर्वसञ्जीविन्यै धीमहि तन्नः कामदकः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारीः तन्नो दुर्गीः प्रचोदयात् भुजङ्गेशाय विद्महे सर्पराजाय धीमहि सुब्रह्मण्यस्वामी प्रचोदयात् भूतनाथाय विद्महे भोपुत्राय धीमहि तन्नो शास्तार प्रचोदयात् हरिहरपुत्राय विद्महे शतनिवनवासाय धीमहि तन्नो अय्यप्पस्वामिः प्रचोदयात् राजाधिराजाय प्रसेकसाकिने नमो भजं वै श्रवणाय कुर्महे समे कामान् कामकामाय मत्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदां ब्रह्मणो वेदामृतेन वृतां हरिः तस्मै ब्रह्म च ब्रह्मा च आयुष्कीर्तिं प्रदानदुः प्रातःकालसन्ध्यापूजां दक्षिण साम्ब परमेश्वरस्वामिगताय नमः स्वस्तिः वेदोक्तसारः मन्त्रपुष्पं समर्पयामि ॐ ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मज दुःखविनाशनलिङ्गं प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रभरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदत्त्वविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुरेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं अनिपतिवेष्टितशोभितलिङ्गं तक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गं भावैभक्तिविदेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवनपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मज दुःखविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्
पापकर्मात्मापापात्मसम्भवः राजनां कृपया देव शरणागतवत्सलमिता शरणं नास्ति त्वमेव शरणं भवः तस्मात् कर्णभावेन रक्ष रक्षो जगदीश्वरः रक्ष रक्षो सम्भव परमेश्वरस्य मृत्युञ्जय स्वामी वेदान्तमहाकालसन्ध्यापूजानि परिश्रुतिः रक्षनमस्कारां समर्पयामि कायेन वाचा वदतेन्द्रियैर्बुद्ध्यात्मनाः प्रकृते स्वभावात् करोमि यत् सकलं परस्मै आचर्यतः सम्भव परमेश्वरस्य मृत्युञ्जय स्वामी वेदान्तमहाकालसन्ध्यापूजं सम्पूर्णं श्री कृष्णार्पणमस्तु मध्ये मध्ये वंशतन्त्र स्ववर्णलोकदोषप्रायश्चित्तादिनामत्रमन्त्रः जपमङ्कस्य च्युतानन्दान् गोविन्दामः गोविन्द गोविन्द गोविन्दाय नमः